दक्षिणदिग्भागे ब्राह्मणारे हरधर्मणस्मिन् वर्तमाने भार्गचान्द्रमानश्री क्रोधिनामसंवत्सरे ग्रीष्मऋतो जय आषाढमासे शुक्लपक्षे प्रतिपद्यां वासरः वासरस्वस्रवासरे सुनक्षत्रे सुयोगे शुभकर्णे यमुनविषयदुष्टायां श्रीमान् श्रीमतः गोत्रस्य परमशिवसगोत्रः पार्वती मन्धेश्वरस्वामिनः श्रीमान् श्रीमतः गोत्रस्य श्रीमान् ग्रह पार्वतीं देशस्वदेवतां श्रीमान् श्रीमतः गोत्रवशः आत्रेयस्य सुनन्दादेवी नामधेयस्य सौकुटुम्बानां श्रीमान् श्रीमतः गोत्रवशः आत्रेयस्य गोत्रवशः सुनन्दादेवी नामधेयस्य सौकुटुम्बानां श्रीमान् श्रीमतः प्रसिद्धिय गोत्रवशः मुनेश्वरराव नामधेयस्य हरितस्य गोत्रवश्य आदित्यानामधेयस्य सौकुटुम्बानां शान्ति होमं करिष्ये। ॐ शमग्निरग्निविस्करच्छन्दशब्दसूर्यः संवादवात्प्रभावस्वः श्रीश्वग्रहाय नमः। ॐ शमग्निरग्निविस्करच्छन्दशब्दसूर्यः संवादवात्प्रभावस्वः श्रीश्वग्रहाय नमः। ॐ शमग्निरग्निविस्करच्छन्दशब्दसूर्यः संवादवात्।